मदनक जनके वीतातंगे महागुणशैवधौ परमपुरुषे नित्यासक्तां श्रुतिं कमलामिव पदपशुपदौ सूलोपेते मनोभवदाहके हृदयां शैवाः जल्पन्ति अभाग्यहता इव स्वामिन् तत्र कथं मोहं कुर्वन्ति इति वर्णयति तत्र के मद वीतातङ्के वीतः नाम गतः आतङ्गः आतङ्गो नाम दोषः तादृश किं मदनजनके महान्तः सेवदौ सेवदिः इत्युक्ते स्थानम् इत्यर्थः नाम मन्मथस्य पिता परमपुरुषः देवानामपि श्रेष्ठः विष्णुः नित्यासक्तां श्रुतिं कमलामिव यदा विष्णुः सर्वदा लक्ष्म्याः उपरि आसक्तः वर्तते तद्वत् लक्ष्मीमिव आसक्ता अथवा परमपुरुषे नित्यासक्ता कमला विष्णु सर्वदा अनुरागयुक्ता लक्ष्मीः तादृश श्रुतिं सर्वमपि वेदं शूलेन पश्यन्तु शूलोपेते मनोभवदाहके पशुपदौ शूलम् इति आयुध विशेषः तेन युक्तः कः पशूनां पतिः ब्रह्मादिदेवानां पतिः इति वा मदनस्य मनोभवः इत्युक्ते मन्मथः तस्य दाहकः शिवः शिवस्य विशेषणद्वयम् उक्तम् स्थूलोपेतः पशुपतिः मनोभवदाहकः मनोभवदाहके स्थूलोपेते पशुपतौ किं वा कर्तुम् इत्युक्ते निहितहृदयां श्रीवाः जल्पन्ति अभाग्यहता इमे तर्हि तेषां हृदयं मनः कथं वर्तते इत्युक्ते अभाग्येन प्राकृत दुष्टकर्मणा नष्टाः च सन्ति नाम शिवः तादृशरूपेण वर्तते इति कृशाणुः तेषां विषये वर्णयति इदानीं पुनः अपि अन्यदपि एकं वदति सूर्यात् आरोग्यमिच्छेत् कमपि हुतवहात् सम्पदुल्लासमिच्छेत् ईशानात् ज्ञानमिच्छेत् अनवधि विभवं मोक्षमिच्छेत् मुकुन्दात् इत्याद्या सत्यवाद्यादिगममुनि गणिति आकलय्यापि विष्णोः शैवां शैवास्त्यजन्तो भत भवहृदये भावयन्ते भवन्ते अस्य श्लोकस्य अयमर्थः अस्य श्लोकस्य अयमर्थः किमित्युक्ते सूर्यात् आरोग्यं वास्करादि चेत् उदमिच्छेत् इति सूर्यात् आरोग्यम् इच्छेत् हुतवहः इत्युक्ते अग्निः इत्यर्थः हुतवहात् अग्नेः सकाशात् सम्पत् उल्लासमिच्छेत् सम्पत् धनसम्पत् अधिकम् इच्छेत् अनन्तरम् ईशानात् शङ्करात् परमात्मविषयकज्ञानम् इच्छेत् अनन्तरम् अनवधि विभवं मोक्षमिच्छेत् अनवधिक सीमारहितम् ऐश्वर्यं कुतः इच्छेत् विष्णोः मुकुन्दात् मोक्षमिच्छेत् जनार्दनात् इति वाक्यमस्ति अतः मुक्तिं ये वाञ्छन्ति तेषाम् एवम् इत्याद्या एवं रूपेण सत्यवादिनः यथार्थमनयः व्यास वाल्मीकादि महर्षयः मुनिभिः बणितिः नाम तेषां वाक्यं आकलय्यापि विष्णोः एतत् सर्वम् उक्तं चेदपि विष्णोः सेवां त्यजन्ति के शैवाः कुतः इत्युक्ते
भवस्य संसारस्य यत् नाशार्थं विष्णोः परिचर्यां ददते भवं शिवमेव भावयन्ति पूजयन्ति नाम तरति शोकम् आत्मविद् मृत्युमुखात् विमुच्यते ईशानः सर्वविद्यानाम् ईश्वर इत्यादि श्रुतिभिः परमात्मानं मोक्षप्रदातारं भगवन्तं विष्णुं परित्यज्य ते तावत् तत्र शिवमेव पूजां कुर्वन्ति इति अद्य श्लोकस्य पुनः एकवारं पठामि। सूर्यात् पञ्चमी विभक्तिः सूर्यात् आरोग्यमिच्छेत् कमपि हुतवहात् सम्पदुत्थानमिच्छेत् ईशानात् ज्ञानमिच्छेत् अनवधि विभवम् मोक्षमिच्छेत् मुकुन्दात् इत्याद्य सत्यवाद्याद्यदिम अमितमुनिभणितिः आकलय्यापि विष्णोः सेवां सैवाश्च जन्तो भव बत भवहतये भावयन्ते भवं ते तेषां रागः कुत्र वर्तते इति पश्यन्तु इति कृशानुः वदति। अनन्तरं पुनःपि वदति तद्विष्णो परमं पदं हितमतः पारे सदा पश्यता सान्द्रं सूरिगणेन निर्मलमहानन्दात्मकं शाश्वतम् अप्रेप्सन्त इमे समेतमनिशं तेतालभूतालिभिः लोकं भीकरमञ्जितुं व्यवसिता माहेश्वरं नश्वरं स्वामिन् तमसः पारे तमः इत्युक्ते अज्ञानं तमसः पारे इत्युक्ते अज्ञान पारम् अज्ञानं पारयितुं तरितुं सदा सर्वदा किं कुर्वन्ति अज्ञाननाशाय अज्ञानविनाशाय किं कुर्वन्ति सदा पश्यता सूर्यकिरणेन सदा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः इति वाक्यमस्ति श्रुतिवाक्यं दा सान्द्रं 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 किं कुर्वन्ति निर्मलमहानन्दात्मकं निर्मलः ज्ञान जन्म मरणादि विकाररहितः आनन्ददायकः सः परमात्मा शाश्वतं विनाशरहितं विष्णोः परमं पदं हितते विष्णोः परमं पदं वैकुण्ठम् अप्रेप्सन्तः न इच्छन्ति नाम सूरिभिः वन्द्यं विष्णोः यत् परमं पदं वर्तते निर्मल आनन्दजनकं शाश्वतं यदि विष्णोः पदं वर्तते नाम विष्णोः पदस्य कृते नाम वैकुण्ठलोकस्य महिमा अत्र उक्ता अस्ति सूरिभिः पश्यन्त सदा सूरिभिः पश्यमा दृश्यन्तं निर्मल आनन्दजनकं शाश्वतं विष्णोः पदं न वाञ्छन्ति तर्हि किं कुर्वन्ति स्वामी इत्युक्ते ते इमे एते तावत् किं कुर्वन्ति इत्युक्ते पेतालभूतालिभिः अनिजं पेतालं नाम पिशाचस्य सेनापतिः इत्यर्थः पिशाच साधारणं पेतालः इति तादृश अनिजं समेतं सर्वदा तैः विद्यमानं भीकरं भयजनकं नश्वरं नाशयुक्तं मागेश्वरं लोकं मगेश्वरलोकं शिवलोकं गन्तुं वञ्चितुं व्यवसिताः सन्ति प्रयत्नं कुर्वन्ति अवगतं वा नाशरहितं नित्यं शाश्वतं विष्णुं पदं परित्यज्य नाशयुक्तं विनाशयुक्तं भयजनकं शिवस्य यत् स्थानं वर्तते शिवलोकं प्राप्तुं वाञ्छन्ति अत्र प्रश्नः भवति कथं एतेषां नश्वरत्वं नाशवत्वम् इत्युक्ते यस्य ब्रह्मच क्षत्रञ्च उभय भवतवोधनः मृत्युर्यस्योपसेचनम् इति तत्र मरण उपसेचनवत् यद्वर्तन्ते इति श्रुतिवाक्यं वदते अतः शाश्वतं विष्णुपदम् आनन्दजनकं परित्यज्य नाशयुक्तं
शिवस्य लोकं गन्तुं सर्वे वाञ्छन्ति इति कृशाणुः पुनः पुनः कथयति। इतोपि विश्वासु सखे गुणग्रहण कुतूहली भूयाः। यथार्थ गुण अंगीकारे कुतूहलमस्ति भवतु किं नित्यं कर्म समाचरन्ति निगमान् शास्त्राणि चाधीयते सन्तन्वन्ति च सत्ततन्तु निचयं चिन्वन्ति भक्त्यादिदीने साम्बं त्र्यम्बकमर्चयन्ति सुजयः शैवा सदैवाधराति येषामीदृशधर्मणां कतिपय दोषा विशक्ष्या न किं। स्वामी पश्यतु भवान्, हे कृशाणो पश्यतु, हे शैवाः तेदपि तेषां गुणा वर्तते। किमित्युक्ते शुचयः पवित्राः शैवाः किं कुर्वन्ति सदा नित्यं सन्ध्योपासनादिकर्म सम्यक् कुर्वन्ति। यदा कालं संध्या नित्यकर्म समाचरन्ति एवं निगमान् वेदान् शास्त्राणि च अध्ययनं कुर्वन्ति। एवं सप्ततन्तु नाम नित्यनैमित्तिकादि यज्ञानां समुदायं सर्वदा सम्यक् अनुष्ठानं कुर्वन्ति। भक्त्या अनन्तरं किं कुर्वन्ति भक्त्या अतिथीन् पूजयन्ति। भक्तिपूर्वकम् अतिथीनां धिन्वन्ति इत्युक्ते प्रीणनं कुर्वन्ति। जुषप्रीणने प्रीतिं कुर्वन्ति। एवं साम्बं त्र्यम्बकम् अम्बया सहित साम्बसहितं साम्बवती इति तत्र साम्बमूर्तिः इति उच्यते शिवस्य। तानि त्र्यम्बकानि नेत्रम् अर्चयन्ति। एवं रूपम् अर्चयन्ति पूजयन्ति। एवं सदैवादरादेशाम् ईदृशधर्मणाम् एतादृश शैवानां बहुगुणसमवेतानां कतिपये दोषाः। स्वामी सर्वेपि शैवाः भवदुक्तरीत्या दोषं न कुर्वन्ति। केचन शैवाः कतिचन एव गुण बहुगुण द्वित्रा एव विशक्याः एवमेव वन्ति न किं न भवन्ति वा। तत्र यदा उदाहरणं लोके वयं वदामः बहवः व्रीगयः लभ्यन्ते क्षेत्रेषु तन्मध्ये व्रीगिरहितमपि किञ्चित् भवति खलु। केवलम् एवमेव इति तत्र शिवानां विषये विश्वावसुः शैवानां विषये विश्वावसुः तेषां स्तोत्रं करोति। अन्यत् पूजयति किं स्मरहर परिचर्या सम्प्रदं तन्यते या जनयति हरिभक्तिं हन्त जन्मान्तरे सा समित दुरितवर्गं स च सुदेववर्गं कुतैव फलहानिः कुर्वतां सर्वपूजां। स्वामिन् स्मरः इत्युक्ते मन्मथः इत्यर्थः। साम्प्रतम् इदु अधुना इदानीं या या किं स्मरहर परिचर्या स्मरः नाम स्मरहरः नाम शिवः तस्य परिचर्या परिचर्या इत्युक्ते पूजा इत्यर्थः। इदानीं शिवस्य या पूजा क्रियते तन्यते क्रियमाणमस्ति कैः जनैः सा कुतः जन्मान्तरेऽस्मिन् हरिभक्तिं जनयति उत्पादयति। स्वामिन् प्रसिद्धः अयं श्लोकः वर्तते पुराणेषु। सूर्यस्य च यो भक्तः सप्तजन्मान्तरं नरः शङ्करस्य च भक्तो भविष्यति शङ्करस्य च यो भक्तः विष्णुभक्तो भविष्यति इति प्रसिद्धं पद्यं वर्तते। कृष्णस्य च यो भक्तः पुनर्जन्म न विद्यते इति पुराणे श्लोकमस्ति। अतः यदा तावत् शिवस्य पूजां श्रद्धया कुर्वन्ति जन्मान्तरे तस्य हरिभक्तिः जायते। हरिभक्त्या किं समित दुरितवर्गं दुरितं नाम पापं पापानां समुदायः हरिभक्त्या विनश्यति। अतः सकल पाप संबंध निवारकं भवति। साधसुदेववर्गं सः भगवान् किं करोति अस्माकं मोक्षं ददाति सूते उत्पादयति। कुतैव फलहानि तर्हि फलस्य हानिरेव नास्ति खलु। फलस्य हानिरेव नास्ति। शिवपूजां ये कुर्वन्ति
तेषां फलहानिरेव नास्ति खलु तदा कथम् उच्यते इति अत्र प्रश्नं करोति। अवगतो वा मैडम श्लोकार्थः? आं स्वामी। इतोपि सा रुद्रभक्तिर्वितनोति भद्रं या विष्णुविद्वेषवास विष्णुः स एव धर्माय भवन्ति धाराः कदापि यान्नाभिमृशन्ति जाराः। पश्यन्तु या विष्णुविद्वेषलवास विष्णुः नाम यः अथवा या रुद्रे भक्तिः अथवा शिवभक्तिः वर्तते शिवभक्तिः विष्णौ द्वेषः प्रीतिः लवलेशोऽपि असगणशीला भद्रं मोक्षं प्राप्ति कल्याणं वितरति। स्वामी वयं सर्वे जानीमः मन्त्रराजपदस्तोत्रम् इति वर्तते। तत्र मन्त्रराजपदस्तोत्रं केन विरचितम् इत्युक्ते शिवेन विरचितम् इति वर्तते। कथं वृत्तोत्पुल्लविशालाक्षं विभक्षक्षेदीक्षितं निनादतत्र विश्वाण्डं विष्णुमुग्रं नमाम्यहं सर्वैरवत्यतां प्राप्तं सबलोकं दिदे सुदं नकाग्रे सकले चक्रे यस्तं वीरं नमाम्यहं पादावट्टब्दपादालं मूर्धा विट्टत्रिविट्टवं भुजप्रविट्टाट्टिदिशं महाविष्णुं नमाम्यहं ज्योतिं षट्केन्दु नक्षत्र ज्वलधादीन्यनुक्रमाद् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहं नरवसिंहवच्चैव रूपं यस्य महात्मनः महाजनं महादम्टं दम्पसिंह इति तत्र मन्त्रराजपदस्तोत्रम् इति वर्तते। तत्र अन्ते किं करोति सः एव परमभक्तः इति तत्र कथयति। अतः पातकं न किमपि भवति त एव धर्माय भवन्ति दाराः। ये दारान् स्त्रियः जाराः जारा इत्युक्ते परस्त्रीं पुरुषाः कदापि अभिमृशन्ति नाम धर्माय एव भवन्ति इति। एतावत् शिवभक्ताः चेदपि ते तावत् विष्णु भक्तियुक्ताः जन्मान्तरे भवितुमर्हति इति पुनः इतः परं किञ्चित् उक्त्वा समापयामः। शेषसायी विद्वेष एव हि मूर्धाभिषिक्तो दोषः पुरुषः। शेषसायी इत्युक्ते विष्णुः शेषे शेते इति शेषसायी तत्र विष्णोः द्वेष एव मूर्धाभिषिक्तः वर्तते इति। कथं नास्तिक्यमावहति नारकमातनोति। स्वामी नास्तिक्यमावहति नास्तिक्यं नाम नास्तिकबुद्धिः प्रौढिं निगन्ति परिलुम्बति सम्पादञ्च आयुक्षुणोत्यदुपजोति समस्तदोषान् देशो मुकुन्द विषयोगतुल्यः। स्वामी विषस्य योगः विषस्य योगेन नाम यः विष्णु यः शिवः विषं भुङ्क्तवान् भोजनं कृतवान् तादृश पदार्थसम्बन्धतुल्यः मुकुन्दविषय विष्णुविषयः द्वेषः। स्वामी विषभोजनेन यदा दोषः भवति तादृशदोषः विष्णुविषये द्वेषः। तर्हि नास्तिकमतं मतिः निश्चयरूपेण सः नरकं प्राप्नोति दुर्गतिं प्राप्नोति पुनः पुनः नरकमेव प्राप्नोति। प्रौढिं निगन्ति प्रौढिं नाम महत्त्वमपि विनाशयति क्षुद्रं परिलुम्बति क्षुद्रं नाम अतीव क्षीणतां प्राप्नोति आयुः क्षिणोति आयुरपि नष्टो भवति एवम् उपजिनोति समस्तदोषान् सर्वानपि दोषान् सः प्राप्नोति। यः शिवभक्तो भवतु भवान् परन्तु विष्णुद्वेष पुरस्सर शिवभक्तिर्मास्तु इति कवेः अभिप्रायः। अवगतो वा? मैडम अवगतं स्वामी। स्वः उपरितनभागः स्वः पश्यामः। धन्यवाद स्वामी दास। धन्यवादः। धन्यवाद स्वामी।